प्रिय मित्रांनी नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सरल संस्कृत संभाषण यूट्यूब चैनल मध्ये। साथियों, जी हाँ, यदि आप पहली बार आप इस चैनल को देख रहे हो तो सब्सक्राइब करेंगे, बेल आइकन बटन को ऑन करेंगे मित्रों। और आइए हम सब आज का ताजा समाचार संस्कृत में सुनते हैं। HAL संस्थाय महारत्न स्थानम बेंगलुरु भारतीय व सर्वकारीय संस्थासु नवरत्नेषु अन्यतमायै HAL संस्थायै अस्मिन् वर्षान्ते महारत्नस्थानमानं प्राप्यते। ततः इतोप्यधिकां स्वायत्ततां प्राप्स्यति। सर्वकारस्य अनुमतिं विना अधिकधनस्य विनिवेशाय अपि अवकाशो लभ्यते। सद्य HAL देशस्य 25 नवरत्न सार्वजनिक वलय घटकेषु अन्यतमा वर्तते। महारत्नस्थानमानं प्राप्तानां संस्थानां पट्टिकायां HAL प्रवेशोऽपि निश्चयेन भविष्यति। महारत्नम इति स्थानमाने प्राप्ते HAL प्रशासन मंडली इतोपि अधिकाधिकारं लभते। सर्वकारस्य अनुमतिं विना 5,000 कोटि रूप्यकपर्यन्तं धननिवेशो कर्तुं शक्यते। नवरत्न विभागस्य संस्थाभ्य एवं 1,000 कोटि रूप्यकपर्यन्तं निवेशाय अवकाशो वर्तते। भारतदेशे विद्यमानाः सर्वकारीय स्वाम्यस्य संस्था प्रमुख त्रिश्रेणीषु वर्गीकृताः महारत्न, नवरत्न, लघुरत्नम् इति स्थानमानं प्रदास्यते। लघुरत्न पट्टिकायाम् 51 संस्थाः, द्वितीय लघुरत्न पट्टिकायां HAT संयोज्य 11 संस्थाः वर्तन्ते। प्रिय मित्राणि, शृणुमः अग्रिम वार्तां वयम्। गणेश पूजायाम् अपि विवादः नवदेहली सर्वोच्च न्यायालयस्य मुख्य न्यायमूर्ते DY चन्द्रचूडस्य गृहे गणेश पूजा प्रवृत्ता। तत्र प्रधानमन्त्री श्री नरेन्द्र मोदी गणेशार्चनाम् अकरोत्। केचन विरोधी पक्षस्य नायकाः एतद्विषयेऽपि आक्षेपान् अकुर्वन्। सर्वेषां नागरिकाणां पूजा स्वातन्त्र्यम् अस्ति। प्रधानमन्त्री पूजायां भागं वहति चेत् को दोषः? प्रिय मित्राणि, अग्रिम वार्तां वयं पुनः शृणुमः। मैसूरु नगरे संस्कृतोत्सवः मैसूरु विवेकानंद युवकाभिवृद्धि संस्थाया आश्रये श्रीमन्महाराज संस्कृत महाविद्यालयस्य सभांगणे सितंबर मासस्य 12 दिनांके गुरुवासरे संस्कृतोत्सवः आचरितः सोत्साहम्। संस्कृत महाविद्यालयस्य प्रांशुपालः डॉक्टर P सत्यनारायणः सभाध्यक्ष पीठं व्यभूषयत्। सुधर्मा गौरव संपादक विद्वान डॉक्टर HV नागराजराव वर्यः संस्कृत साहित्य वैशाल्यम इति विषये अभाषत। न्यायशास्त्र प्राध्यापकः डॉक्टर MA अल्वार वर्यः संस्कृते वैज्ञानिकं साहित्यम् इति विषये उपन्यासम् अकरोत्। विद्यार्थिनः गीत नृत्यादि प्रदर्शनम् अकुर्वन्। एकं मंडलम् एकम् उत्पन्नं बहरैन देशस्य भारतीय राजदूत कार्यालये कश्चन रोमाञ्चकः कार्यक्रमः आयोजितः वर्तते। तत्र पंजाब राज्यस्य प्रवासोद्यम विभागेन एकं मंडलम् एकम् उत्पन्नम् इति योजना प्रदर्शिता। राजदूत कार्यालयस्य वर्णरञ्जितासु भित्तिषु पंजाब राज्यस्य श्रीमती संस्कृतिः परम्परा च अभिव्यक्ता आसीत्। तथैव भवने स्थापितानि वैविध्यमयोत्पन्नानि पंजाब राज्यस्य संस्कृतिं प्रतिबिम्बयन्। अस्मिन् मासे पंजाब राज्यस्य सांस्कृतिक आर्थिक प्रमुख विचारान् बहरैन नगरे स्थितान् भारतीयान् प्रति प्रापयितुं प्रयत्नः क्रियते इति आयोजकाः अवदन्। उद्घाटन कार्यक्रमे स्थलीयाः पंजाबी भाषा भाषिणः जनाः भागम् अवहन्। महिलानां नेतृत्वयुता संस्था पंजाबी विशार्ख्या अपि कार्यक्रमे प्रमुखपात्रं निरवहत्। समारंभे पंजाब राज्यस्य पाक पद्धतिरपि
परिचायिता। अनया योजनया प्रतिमासं भारतस्य एकस्य राज्यस्य परिचयः कार्यते, प्रत्येकं मण्डलस्य वैशिष्ट्यं परिचाय्यते। प्रिय मित्राणि, अग्रे पुनः वयं नूतनवार्तां शृणुमः। सहकारस्य दिनम् आचरितं विश्वसंस्था दक्षिण सहकारस्य अन्ताराष्ट्रिय दिनम् अस्य मासस्य 12 दिनाङ्के आचरितम् अभवत्। दक्षिण सहकार द्वारा उत्तमं स्वस्तनं दिनम् इति दिनाचरणस्य ध्येयवाक्यम् अस्ति। विश्व संस्थायाः सदस्य राष्ट्रेभ्यः दक्षिण सहकार मौल्यस्य तत्प्रयोजनस्य च विचारान् पुनः उच्चरितुम् अवकाशः दिनाचरण द्वारा प्रदायि। दक्षिण सहकार दक्षिण भागस्य जनानां देशानां च एकतायाः अभिव्यक्तिः अस्ति। अतः दिनाचरणम् इदं दक्षिण देशानां राष्ट्रिय योगक्षेमाय योगदानं प्रयच्छति। दिनाचरणस्य सन्दर्भे दक्षिण देशानां स्वावलम्बनाय अभिवृद्धये च प्रयत्नः कृतः। 63-2000 योजना काचित् दिनाचरण समय अकारी। आयोगाः संरच्यन्ते। ढाका बांग्लादेशस्य मध्यांतर सर्वकारः संविधानादिषु 6 प्रमुख क्षेत्रेषु सुधारणाम् आनेतुं 6 आयोगाः संरच्यन्ते इति अघोषयत्। इति सर्वकारस्य मुख्य सूचना प्रदाता मुहम्मद यूनुसः अभणत्। संविधान से निर्वाचन व्यवस्थायाः न्यायाङ्ग विभागस्य भ्रष्टाचार विरोधी विषयस्य सार्वजनिक प्रशासनस्य आरक्षणस्य च क्षेत्रेषु सुधारणायै आयोगाः संरच्यन्ते। येषाम् आयोगानां मुख्यस्थाने 6 प्रख्याताः नागरिकाः नियुक्ताः इति यूनुसः अब्रवीत्। मुख्यस्थैः सह चर्चां कृत्वा आयोग सदस्यानां चयनविचारः बहिष्क्रियते। अक्टोबर मासस्य प्रथम दिनाङ्कात् प्रायशः एते आयोगाः कार्यम् आरप्स्यन्ते। अग्रिमाणां षण्णां मासानाम् आभ्यन्तरेव स्वकार्याणि एते आयोगाः समापयन्ति। विवृतिं च प्रददति इति निरीक्षा। आयोगानां विवृतेः आधारेण सर्वकारः अग्रिमस्तरेषु प्रमुख राजकीय पक्षैः सह समालोचयति। न्याययुत निर्वाचन व्यवस्था उत्तमं प्रशासनं च सुधारणा योजनासु प्रमुख। यतः इतरे अंशाः निर्वाचन व्यवस्थायाः सुधारणाया एव परिष्कर्तुं शक्यन्ते। एवमेव सर्ववर्गीयाणां जनानां प्रातिनिध्यं हिताशक्तिं च दृढीकर्तुं संविधानस्य सुधारणा अपि अत्यन्तम् आवश्यकम् अस्ति। अतः एव आयोगानां विवरतायाः निरीक्ष्यन्ते इति यूनुसः व्रणोत्। प्रियमित्राणि, अग्रिमवार्तां वयं पुनः शृणुमः। दुर्गा पूजा संगीतं च मास्तु। ढाका बांग्लादेशे हिंदूनां सुरक्षा प्रश्नानाम् उद्भवे एव अजान नमाज संदर्भे दुर्गा पूजां न कुर्वन्तु, संगीतं वाद्यानां च उपयोगं न कुर्युः इति यूनुस् नेतृत्वस्य मध्यांतर सर्वकारः हिंदून् व्यजिज्ञपत्। नमाज करण समय एतादृश कार्याणि स्थगनीयानि। अजान संदर्भे 5 निमेष पूर्वं पूजा संगीताभ्यां विरामः प्रदातव्यः इति गृह विभागः हिंदून् असूचयत्। मित्राणि, अग्रिम वार्तां पुनः वयं कुटिला राजनीति हिंदूनाम् एकतां न सहते। विद्वान डॉक्टर वीडी हेगड़े मैसूर। कुटिला राजनीति बहुरूपा, तस्याः इतिहासो मनुष्य इतिहासवत् पुरातना। भारते हिंदवो बहुषु जातिषु नाना कारणैः विभक्ताः। सर्वा जातयः स्वां स्वां उपसंस्कृतिं बिभ्रत्। तासाम् अध्ययनं कुतूहलं वर्धयत्। भविष्यति काले हिंदवः संहताः भूत्वा एव स्वास्तित्वं रक्षितुं शक्नुवन्ति, नो चेत् ते
जगति तलाद अदृश्यताम यास्यन् हिंदुषु अदृश्यताम गतेषु तैः सृष्टो ज्ञानराशि अनधीतो विस्मर्यते। साहित्यं व्याकरणं वेदांत इति आदीनाम् अध्ययनं परंपरागतं शोभनं विभाति, किंतु कुटिला राजनीतिः हिंदून् विभक्तान् एव दिदृक्षते इति एतत्तु विषादस्थानं। सम्प्रति जाति जनगणना बहुभिः राजकीयपक्षैः तन्नेत्रेभिश्च प्रयाच्यमाना वर्तते। राहुलस्तु तामेव तारकमन्त्ररूपेण स्वीकरोत्, अपि च उच्चैर्भाषते। तस्य मुखान्निःसृतम् एकैकं वचोऽपि साभिप्रायं सप्रयोजनं च। जाति जनगणना कार्यताम्, किन्तु राजकीय क्षेत्रे तस्याः उपयोगो मा भूत् इति राष्ट्रीय स्वयंसेवक संघेन सुष्ठुक्तम्। जातिभिः विभक्तानां हिन्दूनां संहतिं रोद्धुं तान् पुनर्विभज्य स्वमतागारं निर्मातुम् एषा जाति जनगणना इति मनसि संशयः समुदेति। लघुजातयो लघुमत्स्या इव तासां संरक्षणं सर्वकारस्य आद्यं कर्तव्यं। जातिषु अपि काश्चित् बलीयस्य काश्चित् दुर्बलाश्च, अतः तासु स्वास्तित्वाय स्पर्धा वरिवर्तते। तासां सह वसतिर्बाधिता मा भूत्। कर्णाटके अत्युन्नता गणेश मूर्तिः गणेश विग्रहो हुब्बल्ली नगरे गणेशोत्सवः कर्णाटके सुप्रसिद्धः। हुब्बल्ली नगरे प्रदेशयो राज्ये एव अत्युन्नतो गणेश विग्रहो प्रतिष्ठापितौ। दाजिबान पेटे प्रदेश एकविंशत्यधिक पादोन्नति अयुत विग्रह प्रतिष्ठापित आसीत्। मराठा मार्गे प्रतिष्ठापितो गजकायो गणपतेः पंचविंशति पादोन्नत्यं 5 टन अधिक भारयुतः वर्तते। संपूर्णं मृत्तिकायां निर्मितो परिसरमित्रं वर्तते। अयं मूर्तिः कर्णाटकस्य अत्युन्नत मूर्तिः इति ख्यातिम् अलभत। श्रीगणेशो विजयते। प्रिय मित्राणि, सम्प्रति सर्वाः वार्ताः अत्रैव समाप्यन्ते। मिलामः वयं पुनः श्वः पुनः अभिनववार्ताभिः सह। अद्य अत्रैव। नमः संस्कृताय।